गणेशाय नमः। श्री शिव महिम्नः स्तोत्रम्। पुष्पदन्त उवाच महिम्नम् आरन्ते परम विदुषो यद्दसदृशे स्तुतिर्ब्रह्मादीनामपि तदवसन्नस्त्वयि गिरः अथा वाच्यः सर्वस्वमतिपरिणामावधिगृणन् मम पेष्यस्तोत्रे हरनिरपवादपरिकरः अतीतपन्थानं तव च महिमा वाङ्मनमयो न तद्यावृत्यायं चकितमभिधत्ते श्रुतिरपि ककस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदेत् पर्वाचीने पतितमनः कस्य न वचः मधुस्पीता वाचं परम अमृतं निर्मितवतस्तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणसहनपुण्येन भवतः पुनामित्यर्थेऽस्मिन् पुरमसनबुद्धिर्व्यवसिता तवैश्वर्यं यत्तज्जगदुदयरक्षप्रलयतो नैव स्तूपस्थं तिसृषु गुणभिन्नाशु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणिं विहन्तं व्याक्रोशिं विदधत इहैके जडधियः सखलुपाय त्रिभुवनम् किमाधारोधाता सृजति किमुपादान्ति च अतश्चैश्वर्ये त्वय्यनवसरदुस्थो कतधियः सुखर्गोऽयं काङ्क्षिं मुखरयति मोहाय जगतः अजन्मानो लोकः किमवयवन्तोऽपि जगतां मनुष्याधारं किं भवविधिर्नादृत्त भवति वा कुर्याद्भुवनजनने कः परिकरो यतो मन्दः त्वां रत्नमरवरसंशेरत इमे त्वयि साङ्ख्यं योगा पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पद्यमिति च ऋषीणां वैचित्रादृजुकुटिलं नानां पथदुषां नृणामेको गम्यस्त्वमत्वयसा मरणव इव महोक्षकट्पाङ्गं परशुरजिनं भस्मपणिनः कपालं चेदीयत्तव वरदतन्त्रोपकरणं सुरातां तां वृद्धिं ददते च भवद्भृप्रणिहितां नहि त्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्वध्रुवमिदं परोधौ राधौ वेद्यगति गदति व्यस्तविषये समस्ते व्यस्तस्मिन् पुरमहनतैर्विस्मित इव सुवज्जिर्रम्य त्वां न खलु ननु दृष्टा मुखरथा तवैश्वर्यं यत्नात् यदुपरि विरिचोर्हरिरथः परिच्छेतुं याता वनलमनलस्कन्दवपुकः ततो भक्तिश्रद्धां भरगुरो गृणद्धां गिरिशयात् स्वयं हस्ते ताभ्यां तव किं नो वृत्तिर्न फलति यत्नानापाद्य त्रिभुवनवैराव्यतिकरं दशास्यो यद्बाहुन् धृतर्णकण्डुपरवशान् क्षिरपद्मश्रेणीरचितचरणाम्भोरुहबलः स्थिरायास्मद्भक्ते स्त्रीपुरहरविस्फुरजितमिदम् अमुष्यत्वत्सेवासमधिगतसारं भुजमनम् कैलास्येऽपि त्वदधिवसतौ विक्रमयतः अलप्नापातालिप्यालसचलितां वशाशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमोपाजितमुह्यति खलः यदृद्धिं सुब्राह्मणो वरदपरमोच्चैरपि सति मदश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः तच्चित्रं सम्यग्वरिवासेतरि त्वच्चरणयोर्न कस्याप्नत्तै भवति शिरस्यस्त्वय्यवनतिः अकाण्डब्रह्माण्डाक्षयचकितदेवासुरकृपा विधेयश्चासिद्ध्यास्ति नयनविषं संवृतव्रतः सकल्माकः कण्ठे तव न कुरुते न श्रियमहो विकारो विश्लाघ्यो भुवनभयभङ्गवसनिनः असिद्धार्था नैव क्वचिदपि सदेवाक्सुरनरे निवर्तन्ते नित्य
शरीरं जगति जयिनो यस्य विशिखः स पश्यन्नेषा पामितरसुरसाधारणं भोत् स्मरस्मर्तव्यात्मा न हि पशुकोपत्य परिभवः मयि पानाघातात् व्रजति सहसा संशयपदम् पदं व्यष्टोघं यद्भुजपरिगरुद्रग्रहकणम् मुहूर्तोऽस्त्यं यत्कलिभृतजटाताडितकथा जगत्रक्षायै त्वं नटसि ननु वामैव विभुता वियद्व्यापी तारा गणगुणितफेनोद्गणमरुचिः प्रवाहो वाराव्य पृषतलुभृष्टाशिरसिते जगद्दीपाकारं जलधिवलयं तेन कृतमित्य तेनैवोन्नेयं घृतमहिमदिव्यं तव वपुः रक्षक्षोणीयन्ता शतकृतिरकेन्द्रोद्धनुरथो रथाके चन्द्रार्कौ रथचरणपाणिः शरदिते दिघक्षोऽस्ति कोऽयं त्रिपुरतृणमाडम्बरविधिर्विधैः क्रीडन्त्योऽथ खलु परतन्त्रः प्रभुधियः हरिस्ते सहस्रं कमलबलिमाधाय पदयोर्यदेको नेतस्मिन् निजमुदहरनेत्रकमलम् गतो भक्तुद्रेकः परिणतिमसौ चक्रवर्तुका त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां क्रतौ सुप्ते जाग्रत्वमसुफलयोगे क्रतुमतां स्वकर्म प्रतस्तं फलति पुरुषाराधनमृते अतस्त्वां संप्रेक्ष्य क्रतुषु फलदानं प्रतिभुवम् शुकौषधं बद्ध्वा कृतपरिकरः कर्मसु जनः क्रियादक्षो दक्षः क्रतुपतिरधिशस्तनुव्रता ऋषीणामार्विद्यं शरणदसदस्यः सुरगणः क्रतोभयशस्पत्तः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तुं श्रद्धा विधुरमभिचाराय हिमकः प्रजानाथं नाथ प्रसभमभिघं स्वां दुहितरं कथं भूतां निरमयशो वृषस्य वपुखा धनुष्पाणिर्यातं दिवमपि सपत्राक्रतममुं त्रसन्तं यद्यापि त्यजति न मृगव्याधरभसः स्वमावण्याशंसा कृतधनुषमह्याय दृढवत् पुरपुष्टं दृष्ट्वा पुरमदनपुष्पायुतमपि यदि त्रैणं देवी यमनिरतदेहार्धघटना तवैते त्वाबद्धा मतवरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचः सहचराश्चिभामस्मालेपः मृगपीन् करोति परिकरः अमङ्गलं शीलं तव भवतु नामैव मतिलम् आपि स्मर्धूणां वरदपरमं मङ्गलमसि मनः प्रत्यक्षित्ते सविधमवधात् यत्तमरुतः प्रभृष्टद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यथा लौचारादं हृद इव निमज्जामृतमये तदत्यन्तस्तत्त्वं किमपि यमिनस्तत्किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं पुतपः त्वमापस्त्वं व्योम त्वमुधरिणिरात्मा त्वमिति च परिच्छन्तामेवं त्वयि परिणता बिभ्रतो गिरं न विद्धस्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं पित्रो वृत्ति स्त्रिभुवनमहोत्रे न पितुरा नकारस्तैर्वर्णाद्रिभिरभिदधतीर्णभिकृते सुप्रियं ते नाम ध्वनिभिरवरोधानमणुभिः समस्तं व्यस्तं त्वां शरणदगृणात्मोमिति पदं भवः शर्वो रुद्रः पशुपतिरथो ग्रहसः महान् सः भीमेशानामिति यदभिधानाश्वतमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रविहित नमोऽस्योऽस्मि भवते नमो नेदिष्ठाय प्रियद वदविष्ठाय च नमो नमक्षोदिष्ठाय स्वरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो
सर्वस्मै ते सदिदमिति सर्वाय च नमः बहुलरजसे विश्वत्पत्तो भवाय नमो नमः प्रबलतमः सत्संहारहराय नमो नमः जनसुखकृते सत्पद्रिक्तो मृणाय नमो नमः प्रमहसि पदे निस्त्रैगुण्यै शिवाय नमो नमः वृषपरिणतिचेतः केशवशन्तचेदम् क्वच तव गुणसिमोल्लङ्घिने शश्वबुद्धिः इतश्चकितमन्दे कृत्तमं भक्तिराधात् वरदचरणयोस्ते भक्तपुष्पोपहारम् हसितगिरिसमं स्यात् सज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पात्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं न याति असुरसुरमुनीन्द्रैरर्चितसेन्दुमौलैर्ग्रन्थितगुणमहिमो निर्गुणस्येश्वस्य सकलगुणवरिष्ठः पुष्पदन्नाभिधानो ऋजलमालालघवृत्तेः स्तोत्रमेतच्चकारः अहरहरनवत्यं भुर्जटैः स्तोत्रमेतत् पठति परमभक्ता शुद्धचित्तपुमान्य स भवति शिवलोके रुद्रतुल्यस्तपात्र प्रचुरतरधनायो पुत्रवान् कीर्तिमांश्च महेशान्न परो देवो महिम्नो न परात्रिः अघोरान्न परो मन्त्रो नास्ति तत्त्वं गुरुः परं दीक्षादानं तव स्थिरं ज्ञानं यागादिकः प्रियः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीं कुसुमदशननामा सर्वगन्धर्वराजः शिशुशशिधरमौलैर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तमनमिदमकार्षे दिव्यदिव्यं महिम्ना सुरवरा मुनिपूज्यं स्वर्गमोक्षैहेतुं पठति यदि मनुष्यः पाजलिर्नान्यचेतः व्रजति शिवसमीपं किन्नरैः स्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनुपम्यं मनोहार्ये शिवमीश्वरवर्णनम् इत्येषां वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रियतां मे सदा शिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यं पठेन्द्रः सर्वपापविनिर्मुक्तः शिवलोके महीयते इति श्रीपुष्पदन्तमुखपङ्कजदीर्घतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन गोप्रणीतो भवति भूतपतिर्महेशः इति श्रीशिवमहिम्नस्तोत्रसम्पूर्णं वा श्रीसाम्ब सदाशिवदेवता।